ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम नारायण नारायण। ಇದು ಎಲ್ಲಿಡಬೇಕಪ್ಪ? ಒಂದು ನಿಮಿಷ ಈ ಪುಸ್ತಕ ಇಟ್ಕೊಳ್ತೀನಿ. ಇದು ಸಂಸಾರ ಉಪವರ್ಣನ. अस्मिन् प्रसंगे भाष्यकारैः उच्यते महति संसारे इति शब्दस्य वर्णनं कथं दुःखरूप उदकं दुःखोदके ग्राहे ग्राहयुक्तः अयं संसारः ग्राहयुक्तः। ग्राहाः के इत्युक्ते तीव्ररोगजरामृत्यु अनन्तरम् अनादौ अनन्ते अनाद्यनन्तश्च संसारः अपारश्च निरालम्बे विषयेन्द्रियजनित सुखलवलक्षण विश्रामे। अयं विषयः विचार प्रकृतः आसीत्। अत्र वयं तु लौकिकदृष्ट्या तु सर्वथा जगद्दुःखमयम् इति न मन्यामहे। वैदिकाः मन्यन्ते सुखस्यानन्तरं दुःखं दुःखस्यानन्तरं सुखं चक्रवत् परिवर्तन्ते सुखानि च दुःखानि च। अत्र पश्य, हिन्दूनाम् अथवा वैदिकानां दृष्ट्यौ जगतः विवेकं जगद्विवेकं कथं कुर्वन्ति? अत्यन्तसामान्याः किं मन्यन्ते? अत्रापि मनुष्यलोके सुखार्थं प्रयतितव्यं, सुखेन जीवितव्यं। क्वचित् दुःखानि आयान्ति, मध्ये मध्ये दुःखानि आयान्ति, तथापि दुःखस्य चिन्ताम् अकृत्वा दुःखपरिहाराय प्रयत्नं कुर्वन्तः दुःखं परिहृत्य सुखेनैव जीवेत्। सुखार्थं प्रयतेतिति सुखार्थं प्रयतेत् पुण्यं च कुर्यात् सुखार्थं प्रयतेत् सुखेन जीवेत् इति एकः सिद्धान्तः। द्वितीयः सुखं दुःखं मिश्रितं भवति। प्रथमपक्षे सुखं प्रधानं, दुःखं क्वचित् आयाति। दुःखं दृष्ट्वा सुखात् न पराजेत। दुःखं दृष्ट्वा यथा तत्र भिक्षुकाः आयान्ति इति न हि किमुच्यते, पाकः न क्रियते गृहे। भिक्षुकाः आयान्ति इति पाकः न क्रियते किं? चोराः सन्ति इति धनसम्पादनमेव न क्रियते किं? चोराः सन्ति कदाचित् आयान्ति, कदाचित् अपहरन्ति, तथापि तत् प्रयत्नपूर्वकं चोरेभ्यः यथा न लभ्येत तथा जागरूकेण भवन्ति। तथा किमपि प्रयत्नं कुर्वन्ति, सम्पाद्य च तत् विशिष्टस्थाने रक्षन्ति, सुखेन च जीवितुमिच्छन्ति। एवं तु सामान्यानां लौकिकजनानाम् अयं सिद्धान्तः। यद्यपि दुःखमप्यस्ति संसारे, तथापि दुःखं परिहृत्य आदौ आगामि दुःखस्य निवारणाय प्रयत्नं कुर्यात्। निवारणमित्युक्ते तस्य परिहरणम् अन्यः, निवारणम् अन्यः। निवारणमित्युक्ते आगमनात् पूर्वमेव तस्य न आगच्छेत् तथा प्रयत्नः। दुःखं नागच्छेत् तथा प्रयत्नः। रोगस्य उत्पत्तेः पूर्वमपि आहारादिनियमानां पालनेन रोगः यथा नोत्पद्यते तथा करणं। तत् प्रिवेन्शन् इति पूर्वप्रयत्नः। पूर्वप्रयत्नः एकः, आगते सति दुःखे तस्य परिहारः, आगतदुःखस्य परिहारः। एवं द्विविधप्रयत्नं कुर्वन् दुःखविषये द्विविधप्रयत्नं कुर्वन् तृतीयः प्रयत्नः सुखप्राप्तये। एवं सुखेन जीवेत् इति लौकिकानां पक्षः। तत्र अधर्मपरिहारोपि परिहारः इत्युक्ते त्यागः।
परिहारस्य अर्थः त्यागोपि भवति। अधर्मपरिहारः अधर्मत्यागोपि दुःखनिवारणायैव, दुःखनिवारणायैव अधर्मपरित्यागः। एवं सुखेन जीवितुं शक्यते। पुण्यकारी यो पापं त्यजति, पापं त्यक्त्वा पुण्यमेव आचरति स सुखेन जीवति इति प्रथमपक्षः। द्वितीयपक्षः महता प्रयासेनापि दुःखं सर्वथा परिहर्तुं न शक्यते, बहूनि दुःखानि आयान्ति, तीव्रदुःखान्यपि। अत एव संसारस्य अथवा जगतः, जगत् कथं तिष्ठति, जगतः स्वभावः कः कीदृशः इति सुखदुःखं मिश्रितम् इति द्वितीयपक्षः। अत एव सुखमपि आयाति दुःखमपि आयाति, उभे अपि आयातः, तत्र चिन्ता का, उभयमपि आयातः। अत एव सुखस्यानन्तरं दुःखं, दुःखस्यानन्तरं सुखं, चक्रवत् परिवर्तन्ते दुःखानि च सुखानि च। द्वितीयपक्षे सुखदुःखयोः साम्यम् उच्यते। प्रथमपक्षे सुखं प्रधानं, दुःखम् अस्ति चेदपि उपेक्षा कर्तव्या। उपेक्षा इत्युक्ते तत् परिहाराय प्रयत्नं कुर्वन्नपि सुखे एव मनः दत्वा, सुखे एव मनः दत्वा सुखार्थं जीवेत्, सुखार्थं प्रयतेत। प्रथमपक्षः। द्वितीयपक्षे सुखदुःखसम्मिश्रितं, सुखदुःखयोः समानस्थानमस्ति उभयोः, सुखदुःखयोः समानस्थानमस्ति। प्रथमपक्षे सुखं प्रधानं, दुःखं तु गौणं। द्वितीयपक्षे सुखदुःखयोः साम्यमस्ति। सुखस्यानन्तरं दुःखं, दुःखस्यानन्तरं सुखम्, उभयमपि आयाति। यदा दुःखम् आयाति तदर्थं किञ्चित् सहनं कुर्यात्, किञ्चित् परिहारं कुर्यात्। यदा पुनः सुखाय प्रतीक्षेत, सुखानुभवाय प्रतीक्षां कुर्यात्। दुःखं शाश्वतं न तिष्ठति, आगतं दुःखं शाश्वतं न तिष्ठति, प्रयत्नेन अपगच्छति। अपगते दुःखे यदा सुखम् आयाति तत् सुखेन जीवेत्, पुनः यथा दुःखं नायाति तदर्थं प्रयत्नमपि कुर्यात्। एवं सुखस्यानन्तरं दुःखं, दुःखस्यानन्तरं सुखम्, उभयमिश्रितं च जीवनम् इति द्वितीयपक्षः। तृतीयपक्षे सुखलवः दुःखमेव आधिक्येन वर्तते, दुःखाधिक्यं सुखलेशम्। दुःखाधिक्यमस्ति, सुखलेशमस्ति। अयं पक्षः विरक्तानां पक्षः, वैराग्यार्थमुपदिश्यते। अत्र भाष्यकारैरुच्यते, अत्र पश्य, जनितसुखलव, विषयेन्द्रियजनितसुखलवमप्यस्ति, किन्तु दुःखं प्रधानतया अस्ति। दुःखं प्रधानतया अस्ति, सुखलेशोऽपि अस्ति। तेन किं जायते? वैराग्यं जायते। किन्तु सर्वथा सुखराहित्यं नोच्यते अस्मत् वैदिकैः। इक बौद्धान् पश्य, बौद्धाः किं मन्यन्ते? एतत् पक्षत्रयं नाङ्गीकुर्वन्ति। एतावत्पर्यन्तं मया त्रयो पक्षाः उपस्थापिताः। त्रयो पक्षाः उपस्थापिता मीन्स् प्रस्तुताः, एते त्रीनपि पक्षान् अनङ्गीकृत्य निराकृत्य ते मन्यन्ते सर्वं दुःखमेव, सुखलेशोऽपि नास्ति। प्रथमपक्षे सुखं प्रधानं, दुःखलेशः। द्वितीयपक्षे सुखदुःखयोः समत्वं। तृतीयपक्षे दुःखाधिक्यं, सुखलेशः। चतुर्थपक्षस्तु अवैदिकानां बौद्धानां किं मन्यन्ते? सर्वं च दुःखमेव। अतमेव व्यवहारे सुखलेशोऽपि नास्ति। अत एव सुखार्थं न प्रयतितव्यं। सर्वाणि कर्माणि, सर्वान् भोगान्, सर्वमपि परलोकं इहलोकं, देवाः, पुण्यकार्याणि, किमुच्यते? पुण्यकार्याणि अपि परित्यजेत्, सर्वं परित्यज्य केवलं योगसाधनं कुर्यात्, निर्वाणार्थं प्रयतेत। वयं वैराग्यार्थमपि जगद्विवेककाले, जगत्स्वभावस्य
विवेककाले वैराग्यार्थं यदा कुर्वन्ति तृतीयपक्षे, अस्माकं तृतीयपक्षे वैराग्यार्थं विवेकं कुर्वन्ति, तत्रापि सर्वं दुःखमिति न मन्यामहे। वैराग्यार्थमुपदेशकालेपि सर्वं दुःखमिति न मन्यामहे। सुखलेशः अस्ति, सुखलेशो वा अस्ति। यद्यपि दुःखं किमर्थम् इत्युक्ते दुःखाधिक्यं किमर्थम् इत्युक्ते अनुभवस्तु एकरूप एव। एतत्तु तत्तत् दृष्ट्या विवेक एव। दृष्टौ भेदः, एतत्त्रयं दृष्टिभेदः एव। अनुभवस्तु एकरूप एव, दृष्टिभेदः। दृष्टिभेदे दुःखभूयिष्ठं सुखलेशः, तेन किं भवति? वैराग्यं जायते। विवेकं कृत्वा अनित्यं सुखमस्ति किन्तु अनित्यमस्ति। सुखलेशः किमर्थम् उच्यते? सुखस्य दुःखेन समानं किमर्थं नोच्यते? उच्यते सुखं यद्यपि अस्ति किन्तु अनित्यम्। अनित्यमसुखं लोकं प्राप्य भजस्व माम् इति श्लोको अस्ति भगवद्गीतायां। विषयेन्द्रिय संयोगजन्यं सुखं यद्यपि अस्ति तदनित्यत्वात्, विषयेन्द्रिय संयोगजन्य सुखम अनित्यत्वात् सुखम अपहाय सुखम विनिर्गत्य पुनः तत् विरहात् दुःखं जनयति। सुखम स्वयं अपगत्य स्वयं अपहृत्य तत् विरहात् दुःखं जनयति। अतएव ये हि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते पुरः। पश्य भगवद्गीता कथं पॉजिटिव उपदिशति। पॉजिटिव इत्युक्ते जीवनं सर्वथा नेगेटिव दृष्ट्या नोपदिशति। विरोधबुद्ध्या नोपदिशति, किन्तु तत्र विद्यमान सद्गुण दुर्गुण उभयमपि अंगीकरोति। अतएव ये हि संस्पर्शजा भो, अयं तु भगवद्गीता श्लोकः। ये हि संस्पर्शजा भोगाः दुःखयोनयः न तु दुःखरूपाः। विषयेन्द्रिय संयोगजन्यं सदा दुःखरूपं भवतीति नार्थः। तत्र मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुखदुःखदाः इत्युक्तम्। अयं तु वैदिकधर्मः। मात्रा स्पर्शास्तु कौन्तेय, मात्रा स्पर्श इत्युक्ते इन्द्रिय विषयेन्द्रिय संयोग। विषयेन्द्रिय संयोगजन्यं जन्याः अनुभवाः कथं भवन्ति? शीतोष्णदाः सुखदुःखदाश्च, शीतोष्णप्रदाः सुखदुःखप्रदाश्च भवन्ति। एवं विषयेन्द्रिय संयोगेन शीतम उष्णं सुखं दुःखं जायन्ते। अनन्तरम् उच्यते ये हि संस्पर्शजा भोगाः दुःखयोनयः। यद्यपि कदाचित् सुखं जायते किन्तु सुखं विनिर्गम्य तद् विरहात् दुःखं जनयति। अतएव दुःखयोनयः दुःखकारणानि न तु दुःखरूपाणि। एवं सुखदुःखं मिश्रितं भवति। अतएव बुधः बुद्धिमान् तादृश अनित्यसुखेषु न रमते। नित्यसुखाभिलाषी नित्यसुखं कुत्र अस्ति? मोक्षे। नित्यसुखाभिलाषी इत्युक्ते मोक्षसुखाभिलाषी। मोक्षसुखाभिलाषी जिज्ञासुः मुमुक्षुः संसारसुखेषु इहलोक परलोकसुखेषु दुःखबाहुल्यं and सुखलेशं पश्यति। अत्र पश्य, उपरितनलोकेषु यथा यथा उपरितनलोकं गच्छति तथा तथा सुखोत्कर्षः दुःखापकर्षः। मनुष्यलोकात् उपरितनलोकं यथा यथा उपरितनलोकं गच्छति तथा तथा पुण्योत्कर्षवशात् सुखाधिक्यं भवति। पुण्योत्कर्षवशात् सुखाधिक्यं भवति, किन्तु तथापि दुःखलेशं तु तिष्ठत्येव। दुःखं
तथा तथा अपकर्षो भवति दुःखस्य, क्रमेण अपकर्षो भवति। ब्रह्मलोके सुखाधिक्यं किन्तु दुःखलेशो भवति। अधोलोकेषु, अधोलोकेषु इत्युक्ते पशुपक्षादिजन्मसु अथवा नरकलोके सुखस्य अपकर्षः, दुःखस्य उत्कर्षः। तथापि नरकलोके अपि सुखलेशो अस्त्येव, सुखलेशः अस्ति। यद्यपि दुःखस्य उत्कर्षः तथापि सुखलेशो अस्त्येव। एवं वैदिकानां पक्षः। किन्तु यत्र सुखाधिक्यमस्ति उपरितनलोकेषु, स्वर्गलोकब्रह्मलोकेषु यद्यपि सुखोत्कर्षः अस्ति, किन्तु दुःखलेशस्य सत्वात्, सुखस्य अनित्यत्वात् तदपि दुःखमेव भाति विरक्तानां। विरक्तानाम् इत्युक्ते पूर्णसुखाभिलाषिणां किं भवति? तदपि दुःखमिव भाति। यद्यपि पूर्णतया दुःखं न भवति, यो पूर्णसुखाभिलाषी, पूर्णमोक्ष, पूर्ण आनन्दाभिलाषी, तस्य सुखोत्कर्षरूप ब्रह्मलोकोपि दट् दुःखलेशवशात् दुःखमिव भाति। अतएव उच्यते अतएव तदपि परित्यज्य पूर्णसुखार्थं मोक्षमेव इच्छेत्। अयं तु वैदिकानां विवेकः। ನೋಡಿ, ವೈದಿಕಗಳ ವಿವೇಕ ಯುಕ್ತಿಯುಕ್ತವಾಗಿದೆಯೋ ಅಸ್ತವ್ಯಸ್ತವಾಗಿದೆಯೋ? ಏಕಪಕ್ಷ ಅಂದರೆ ಎಕ್ಸ್ಟ್ರೀಮ್, ಅತಿವಾದः तत्र अस्ति। बौद्धानां पक्षे अतिवादो अस्ति। बौद्धानां दोषं न पश्यन्ति। बौद्धमतमेव श्रेष्ठः, वैदिकमतमेव उच्यते असमानता, किञ्चित् अन्यस्य दलनं दमनञ्च, अन्यजातीनां दलनं दमनं, केवलं स्वार्थपरता। एवं वैदिकधर्मस्य किमुच्यते दोषभूयिष्टस्य वर्णनं, दोषभूयिष्टत्वेन अथवा दोषमात्रस्यैव वर्णनं, सदोषस्य वर्णनम् ಅಂದರೆ नेगेटिव्। दट् नेगेटिव् इत्यस्य शब्दो नास्ति। अस्मत् संस्कृतभाषायां सर्वथा नेगेटिव् वर्णनम् इति नेगेटिव् शब्दो नास्ति। आधुनिकैः नेगेटिव् शब्दसमानार्थकः नूतनशब्दः उत्पादितः। सकारात्मक नकारात्मक इति, नकारात्मकः नेगेटिव्, सकारात्मक इति पासिटिव् इति कृत्रिमपदम् उत्पादितम् अस्मज्जनैः, न तु साम्प्रदायिकैः आधुनिकजनैः। संस्कृतभारत्यादि आधुनिकसंस्कृतं तत्। प्राचीनसंस्कृते दुःखमात्रत्वम् उच्यते। नेगेटिव् इत्युक्ते सर्वं सदोषत्वं, दोषमात्रत्वं, सर्वदोषत्वम् एवं। सर्वथा दोषत्वं, दोषमात्रत्वं। दोषमात्रम् इत्युक्ते केवलदोषो अस्ति, नान्यत् किमपि गुणः नास्त्येव इति। पासिटिव् इत्युक्ते सगुणं, नेगेटिव् इत्युक्ते सदोषं। सर्वथा दोषमयं, सर्वथा गुणमयं। गुणमात्रत्वम् इस् टोटल् पासिटिव्, दोषमात्रत्वं दोषमयत्वं, सर्वथा दोषमयत्वम् इति टोटल् नेगेटिव्। अस्मत् द वे आफ् साम्प्रदायिकानां वर्णनम् एवं भवति। तत् सकारात्मक नकारात्मकः इति अक्षरानुवादः वैदेशिकभाषायाः। नो, इफ् यू वाण्ट् टु यूस् यू कैन् यूस् इट्। यदि इच्छति प्रयोगं कुरु, किन्तु साम्प्रदायिकानाम् आधुनिकानां भेदः कः इति वदामि। यथेष्टं सकारः नकारः इच्छति चेत् येषु दिनेषु बहुत्र दृश्यते। अतएव अस्मत् वैदिकधर्मः किमुच्यते? वास्तविकदृष्टिम् अवलम्बते। जीवन वास्तविकदृष्टिम् अवलम्ब्य विचारं करोति, न तु केवलं पक्षपातदृष्टिं। पक्षपातदृष्ट्या सर्वमपि जगत् दुःखमयं, दुःखमात्रमयम् इति मन्यते चेत् लौकिकव्यवहारे विकासः, व्यवहारे आर्थिकसामाजिक सुखभोगादीनां विकासो न भवत्येव। केवलं सन्यासमयमेव भवति जीवनम्। अतएव बौद्धानां सिद्धान्ते केवलं सन्यासिनः एव भवन्ति, अन्येषां स्थानमेव नास्ति।
केवलं सन्यासधर्मः एव सर्वत्र। अत एव चतुर्विधपुरुषार्थम् अङ्गीकरोति वैदिकधर्मः। पश्य, चतुर्विधपुरुष अर्थकामपुरुषार्थौ अपि अङ्गीकरोति। अर्थकामपुरुषार्थौ धर्मः किमर्थः? परलोकसुखार्थं। सुखोत्कर्षार्थं परलोकसुखार्थं धर्मः। इहलोके अर्थकामसुखार्थं इहलोकः। वैराग्यार्थमुच्यते पूर्णसुखमस्ति, यत्र पूर्णसुखापेक्षया इहलोके वा परलोकेषु वा पूर्णसुखं नास्ति। अत एव पूर्णसुखं तु एतत् सर्वं परित्यज्य केवलं तदर्थं प्रयतेत् पूर्णसुखं स्तु केवलं मोक्षे एव लभ्यते। एवं विरक्ताय तथोपदेशः। केवलं विविधस्तरेषु उपदेशो भवति। वस्तुनिष्ठः, वस्तुनिष्ठः इत्युक्ते रियलिस्टिक्, वास्तविकदृष्टिं, वस्तुनिष्ठदृष्टिम् अवलम्बते वैदिकधर्मः, न तु बौद्धानां। बौद्धानाम् अतिवादः दृश्यते। अतिवाद इत्युक्ते विद्यमानमुपेक्ष्य, प्रपञ्चस्य वास्तविकसत्यमुपेक्ष्य, व्यवहारसत्यमुपेक्ष्य भाषते सर्वमनित्यं सर्वञ्च दुःखमयमेव। केवलदुःखमयं भवति किम्? तत्तु विरक्तानामेव, न तु अविरक्तानां तथा उपदेशो न भवति। अन्यच्च सर्वेषां वैराग्यं न जायते, सर्वेषां समानतया वैराग्यं जायते किं? मनुष्याणां सर्वेषां वैराग्यं न जायते एव। केवलं सुखाभिलाषिणो भवन्ति, इहलोकसुखाभिलाषिणः परलोकसुखाभिलाषिणो भवन्ति। अत एव तदर्थं कर्म धर्मानुगुण्येन कर्माणि आचर्य, धर्मानुगुण्येन कर्माणि अनुष्ठाय सुखमनुभूय, इहलोकसुखं वा परलोकसुखं वा अनुभूय तत्र सुखस्य अनित्यत्वं दुःखमिश्रितत्वम् एतत् परिगण्य एतत् विचार्य वैराग्यं प्राप्नुयात्। सुखस्य अनित्यत्वं दुःखसम्मिश्रितत्वं, सुखस्य अनित्यत्वं दुःखमिश्रितत्वं च विज्ञाय वैराग्यं प्राप्नुयात् इत्येव पूर्णसुखार्थं वैराग्यं प्राप्नुयात् इति वैदिकधर्मः उपदिशति। किन्तु बौद्धधर्मः सर्वेषां सर्वमपि दुःखमयम्, इहलोकमपि दुःखमयं परलोकमपि दुःखमयं, इहलोकं सर्वथा दुःखमयं, दुःखमात्रमस्ति, सुखलेशोऽपि नास्ति इति। किमेवं वस्तुनिष्ठः विचारः? ಇದು ಬೌದ್ಧರಿಂದ ಇಸಿ ನಾವು ಬೌದ್ಧರು ಬೌದ್ಧ ಮತ ಕುರಿತು ಶಂಕರಾಚಾರ್ಯರು ಏನು ಹೇಳಿದ್ದಾರೆ ಅಂದರೆ ಕ್ಷಣಿಕವಾದ ಶೂನ್ಯವಾದ ಇದೇ ಮಾತಾಡ್ತಾರೆ ಎಲ್ಲರೂ. ಈಗ ನಾನು ಹೇಳಿದ್ದು ನೋಡಿದ್ದು ಕಾಮನ್ ಮ್ಯಾನ್ ಕ್ಯಾನ್ ಅಂಡರ್ಸ್ಟ್ಯಾಂಡ್ ಬೆಟರ್. ಸಾಮಾನ್ಯ ಜನಾನಾಂ ಕೃತೆ ಅಯಂ ಕಥಂ ಸ್ಪಷ್ಟ ವಿವೇಕೋ ಅಸ್ತಿ ಉಭಯೋರ್ ವಿವೇಕೆ ಕೃತೆ ತುಲನಾಯಾಂ ಕೃತಾಯಾಂ ಕಥಂ ಸ್ಪಷ್ಟ ಭೇದೋ ಅಸ್ತಿ ಏವಂ ಲೌಕಿಕಾಃ ಅಪಿ ಅವಗಚ್ಚಂತಿ. तीव्र अत्र पश्य विषयेन्द्रिय संयोगजन्य अत्र विषयेन्द्रिय तत्र तत् समस्तपदस्य संयोगो भवेत्. तत्र वृथैव किमुच्यते विरामस्थानमस्ति, रिक्तस्थानमस्ति. रिक्तस्थानं विषयेन्द्रियानन्तरं तत्र आकाशो अस्ति, अवकाशो अस्ति. तत्र संयोजयति विषयेन्द्रियजनित इति. उभयोर्मध्ये तत् स्पेस् न त्यजेत्, अवकाशं न त्यजेत्. सो विषयेन्द्रियजनित सुखलवलक्षणविश्रामे. सुखलवमित्युक्ते सुखलवमिति वैराग्य विरक्तानां दृष्टिरियम्. सुखलवमस्ति, सुखलवं दुःखात् मध्ये मध्ये विश्रामं ददाति. अयं सुखलवः संसारे संसारस्तु दुःखभूयिष्ठः, मध्ये मध्ये सुखलवमपि आयाति. सुखलवस्य प्राप्त्या तत् सुखलवः विश्रामं ददाति, दुःखस्य विश्रामं मध्ये मध्ये ददाति. दुःखभूयिष्ठत्वात् तस्मात् विरज्येत.
तस्मात् वैराग्यार्थमयम् उपदेशः। अयं तु महति संसारे इत्युक्ते संसारवर्णनप्रसङ्गे भाष्यकारैः एवं वर्ण्यते। सी तत्र भाष्यकारः मोक्षपुरुषार्थमेव प्रधानतया उपदिशति। मोक्षपुरुषार्थप्रधानः भाष्यकारोऽपि सुखलेशं संसारे अङ्गीकरोत्येव। सी वैराग्यप्रधानोपदेशकः भाष्यकारः, वैराग्यदृष्ट्या उपदेशकः कर्मफलानि इह लोकं परलोकं सर्वम् उपदिशन् भाष्यकारः सुखलेशं संसारे अस्ति इति अङ्गीकरोति। सर्वथा दुःखमयमिति न मन्यते। तत् केवलं बौद्धानां विशेषः। इट् इस् स्पेशल्। विशेषः इत्युक्ते स्पेशल्। दट् ಈಸ್ ಸ್ಪೆಷಲ್ ಟು ಬುದ್ಧಿಸ್ಟ್ಸ್ ಎಂದು ಹೇಳಬೇಕಾದರೆ ಬೌದ್ಧಾನಾಂ ವಿಶೇಷಃ। It is special to Buddhists. It is special means it is teshameva visheshah, na tu asmakam, na vayam tatha angikuर्मः। बौद्धानामेव विशेषोऽयं यत् सर्वं जगत् दुःखमयत्वेन अङ्गीकारः। सुखलेशाभावपूर्वकं सुखलेशस्यापि अभावपूर्वकं सर्वस्य दुःखमयत्वं, न तु दुःखभूयिष्ठं दुःखमयत्वमेव। सर्वस्य दुःखमयत्वाङ्गीकारः बौद्धानां विशेषः, न तु अस्माकं वैदिकानाम्। एवं बौद्धानां पक्षे किञ्चित् अतिवादः दृश्यते। वास्तविकदृष्टिमुपेक्ष अतिवादः। अतिवाद इत्युक्ते अध्यारोपो भवति, पक्षपातो दृश्यते। एवं किल? पक्षपातो अस्ति, अध्यारोपो अस्ति, वस्तुनिष्ठदृष्टिर्नास्ति, पक्षपातो अभूत्। अयं विवेकः किमर्थः? कंपैरिजन, तुलना किमर्था इत्युक्ते वैदिकानां वैशिष्ट्यज्ञानाय, वैदिकधर्मस्य वैशिष्ट्यं पश्य। अंद्रे वन्स वी अडॉप्ट देयर प्रेजुडिस्ड व्यू, पक्षपात दृष्टिः एकदा अवलम्ब्यते चेत् अस्मत् दृष्टिः सर्वत्र दोषमयो भवति, सर्वत्र दोषयुक्तो भवति। अस्माकं दृष्टिं रक्षेत्, दोषमयं न कुर्यात्, दोषमयीं न कुर्यात्। दृष्टि इति स्त्रीलिङ्गशब्दः। अस्माकं दृष्टिं विवेकदृष्टिं रक्षेत्, वस्तुनिष्ठदृष्टिं, वस्तुनिष्ठ इत्युक्ते ऑब्जेक्टिव रियलिस्टिक, वस्तुनिष्ठदृष्टिं रक्षेत्, वास्तविकदृष्टिं रक्षेत्, पक्षपातं नावलम्बेत, पक्षपातदृष्टिं नावलम्बेत। वैदिकानां विशेषः। अतएव इहलोकपुरुषार्थः, परलोकपुरुषार्थः, मोक्षपुरुषार्थः, सर्वविधपुरुषार्थाः साधयितुं शक्यन्ते वैदिकदृष्ट्या, वैदिकधर्मे। अतएव वैदिकधर्मः समग्रः, सर्वपुरुषार्थान् अङ्गीकरोति। इहलोकपुरुषार्थं, परलोकपुरुषार्थं, सर्वेभ्यः विरक्तानां मोक्षपुरुषार्थं, सर्वविधपुरुषार्थान् अङ्गीकरोति। अतएव वैदिकधर्मः एव समग्रः, अन्यमतेषु नास्ति। अन्यमतेषु इहलोकसुखप्रधानाः अथवा परलोकस्वर्गसुखप्रधानाः, तत्रापि पुनः वैराग्यं नास्ति, ब्रह्मलोको नास्ति, मोक्षोऽपि नास्ति। इस्लां क्రైस्तमतयोः परलोकप्रधानाः, यद्यपि परलोकं वदन्ति प्रधानत्वेन, तथापि इहलोकसुखान्यपि अनुभवन्त्येव। अधर्मपूर्वकमपि इहलोकसुखानि अनुभवन्ति। तत्र अधर्मत्यागो नास्त्येव। तेषाम् इस्लां क्రైस्तमतयोः अधर्मत्यागो नास्ति। अधर्मेणापि परान् वञ्चयित्वापि, परान् अपहृत्यापि इहलोकसुखम् अनुभवेत्। यतः ईश्वरेण अनुमतं तत्। परवञ्चनं, परस्य भोगस्य, परभोगानां, परसम्पत्तेः अपहरणम्, अपहृत्य एते सैतान् पूजकाः, अतएव तेषां सम्पत्ति, तेषां सम्पदः अपहर्तुं शक्यते। तत्र पापं नास्ति। एवं पापमिश्रितं तेषां सुखं, तेषां यद्यपि स्वर्गः इति वदन्ति, हेवन् इति वदन्ति, तेषां हेवन् शुद्धं नास्ति, तत्र पापमिश्रितमेव अस्ति।
पश्य एक्स्ट्रीम् वादः अस्ति, अतिवादो अस्ति तत्र। बौद्धानामपि अतिवादः, जैनानाम् अतिवादः, इस्लां क्रिस्तमतयोरपि अतिवादः, सर्वत्र अतिवादः। एकपक्षः, एकदेशः, एकपक्षः, समग्रता। यदा स्वर्गं वदामः तत्र दुःखमिश्रितं स्वर्गं नाङ्गीकुर्मः। स्वर्ग तत्र दक्षिणायनमार्गे यो गच्छति स एव स्वर्गं प्राप्नोति। तत्र पापरहितः एव स्वर्गं गच्छति। पापरहितः यो पुण्यमाचरति, यः पुण्यमाचरति स एव स्वर्गगामी भवति, स्वर्गं गच्छति, पापी न गच्छति। ते अत्र तु तेषां पापमपि अनुमतं भवति, स्वर्गप्राप्तिं किमुच्यते अनुमन्यन्ते, स्वर्गप्राप्तिम् उपदिशन्ति। पापिनामपि स्वर्गप्राप्तिम् उपदिशन्ति ते। अधर्माचरणमपि ते स्वर्गसाधने, स्वर्गप्राप्तेः साधने अधर्ममपि साधनम्। अन्येषाम् अन्यमतीयानां हिन्दूनां वञ्चनम्, अपहरणं, तेषां किमुच्यते तेषां सम्पदः अपहरणं, भोगस्य अपहरणम्, एतदपि तेषाम् उत्पीडनं, एतत् सर्वमपि स्वर्गसाधनत्वेन अङ्गीक्रियते। सैतान् निन्दा यथा असुराणां निन्दा इति माध्वैरुच्यते। असुरनिन्दा, असुरद्वेषोपि मोक्षसाधने ते वैकुण्ठसाधनं मन्यन्ते। ते अपि तथैव मन्यन्ते। अत एव पापमिश्रितसाधनं तेषां। यद्यपि स्वर्गं शुद्धं सुखमयमिति मन्यन्ते, तथापि पापमिश्रितमेव तेषां साधनं। द्वेषमिश्रितं, द्वेषमपि अङ्गीकुर्वन्ति, पापमपि अङ्गीकुर्वन्ति ते। अस्माकं स्वर्गसाधनत्वेन पापमिश्रितं वा द्वेषमिश्रितं वा स्वर्गसाधनं न भवति। दक्षिणायनमार्गे द्वेषमिश्रितं साधनं नाङ्गीक्रियते। तस्य दुःखमपि अनुभोक्तव्यमेव। तस्य फलत्वेन, अधर्मस्य फलत्वेन दुःखमपि अनुभोक्तव्यमेव। पश्य कथं समग्रता अस्ति, युक्तियुक्तमस्ति, विवेकपूर्वमस्ति वैदिकपक्षः। वैदिकानां पक्षः इहलोकविषये, स्वर्गादिपरलोकविषये, नरकादिलोकविषये, परलोकविषये, पुनः मोक्षविषये, सर्वविविधपुरुषार्थविषयेषु अपि समग्रदृष्टिः, विवेकपूर्विका दृष्टिरस्ति। कुत्रचिदपि पक्षपातो नास्ति। पश्य वैदिकानां पक्षः। अत एव वैदिकानां पक्षः नित्यशुद्धः, सर्वथा किमुच्यते सविवेकः एव। सविवेकः इत्युक्ते इट इज ए लॉजिकल एंड इट इज ए रीजनेबल। विवेकयुक्तः सविवेकः, न तु अविवेकः पक्षपातयुक्तः यथा तेषां। प्रेजुडिस्ड एंड इल्लॉजिकल। अस्माकं तु सविवेकः समग्रः। तेषां पक्षपातयुक्तः एकदेशः, अधर्ममिश्रितः, अविवेकयुतः। अविवेकमित्युक्ते इल्लाजिकल, युक्तिविरुद्धमपि भाति तेषां। सर्वेषाम् एकदेशः, युक्तिविरुद्धञ्च। अस्माकं विविधपक्षेषु इहलोकपक्षं पश्य। इहलोकसुखार्थमपि पापं कृत्वा इहलोकसुखम् अनुभवेत् कुत्रापि नास्ति। पापं कृत्वा इहलोकसुखम् अनुभवेत् कुत्रचिदपि नास्ति। धर्मेणैव अर्थकामपुरुषार्थप्राप्तिः, धर्मेणैव अर्थकामपुरुषार्थप्राप्तिः। अत एव इहलोकसुखे अपि विवेको अस्ति, विवेकपूर्वक साधनमुपदिश्यते। तत्रापि अधर्मत्यागपूर्वकमेव केवलधर्मेणैव इहलोकसुखमपि अनुभूयते। परलोकार्थम् अवश्यं नूनं अधर्मत्यागः, धर्मानुष्ठानं भवेत्। पुनः विरक्तस्य केवलं मोक्षार्थम्। एवं सर्वत्र समग्रता अस्ति, सविवेकत्वमस्ति अस्मत् वैदिकपक्षः। समग्रोऽपि अस्ति, सविवेकोऽपि अस्ति, सर्वजनानाम् उपयोगी भवति। तेषां सर्वजनानाम् उपयोगं न भवति।
बौद्धानां गृहस्थधर्मः, गृहस्थधर्मे गृहस्थधर्माय उपदेश एव नास्ति, परलोकपुरुषार्थाय साधनं नास्ति, निन्दैव क्रियते। परलोकसाधनस्य निन्दा, इहलोकसाधनस्य निन्दा, सर्वेषां निन्दा। अत एव बुद्धेनैव साक्षात् उपदिष्टं वैदिकसाधनानां निन्दा, परलोकस्य निन्दा तत्र तत्र दृश्यते। अत एव ते वैदिकद्वेषिणः अभूवन्ते। ते मन्यन्ते ओ बुद्धः ते अत्र पश्य, आधुनिकाः मन्यन्ते, आधुनिकाः इत्युक्ते वैदेशिकाः, इंडालजिस्ट् इति, भारतीयशास्त्रविदः, भारतीयशास्त्रान्वेषणविदः, इंडालजिस्ट्। ते मन्यन्ते बुद्धः केवलं यज्ञेषु पश्वालम्बनमस्ति, पशुहिंसा, यज्ञेषु पशुहिंसा विरोधी, वर्णव्यवस्था विरोधी, ब्राह्मणानाम् आधिक्यं, ब्राह्मणाः अन्यान् उत्पीडयन्ति, अन्यवर्णान् उत्पीडयन्ति, अत एव ब्राह्मणविरोधी, हिंसाविरोधी, तत्सर्वं विहाय अन्यविषयेषु उत्तमोत्तमं साधनम् उपदिष्टवान् इति वदन्ति। अस्ति किम्? न केवलं पशुहिंसा, यज्ञेषु पशुहिंसा निन्दा, यज्ञेषु पशुहिंसा निन्दा, निन्दायाः अर्थः एव नास्ति, सर्वथा अविवेकः एव तत्र। तत्तु विस्तरेणैव विचारितम् अस्माभिः। विचारितो न वा? कुत इत्युक्ते यद्यपि यज्ञेषु देवतानां आराधनाय, आराधनम् इत्युक्ते सन्तोषणम्, आराधनशब्दस्य अर्थः सन्तोषणम्, देवतानां सन्तोषणाय पशुवधः न कुर्यात्, पशुवधं न कुर्यात्, किन्तु आत्मने उपभोगाय, मांसभक्षणाय, मांसाशनाय तु कर्तुं शक्यते। अयं पशुहिंसा विरोधः एतादृशः बुद्धस्य। पशुहिंसा विरोधः एवं भवति किम्? आत्मनः उपभोगाय कर्तुं शक्यते, किन्तु देवतानां निवेदने एव आक्षेपः, देवता विनिवेदने, देवता समर्पणायैव आक्षेपः, किन्तु आत्मनः उपभोगाय आक्षेपो नास्ति। तत्र तेषां पशुहिंसा विरोधोपि अविवेकपूर्वकः एव अस्ति। कर्मविरोधः किमर्थः? कर्मणा, पुण्यकर्मणा स्वर्गलोक प्राप्यते, इहलोकेपि केचन सुखानि भवन्ति, अस्त्येव। किमर्थं तेषां सर्वथा त्यागः क्रियते? वैराग्यार्थम् उपदिश्येत, किन्तु सर्वथा निन्दा किमर्थः? वैराग्यार्थम् उपदेष्टुं शक्यते, समयोपि अभूत्, किन्तु सर्वथा निन्दा किमर्थः? बुद्धेन सर्वथा निन्दा कृता। कश्चन मयोक्तं कश्चन संध्याम् अनुतिष्ठन् अर्घ्यप्रदानं करोति, अर्घ्यं सूर्याय प्रददाति। बुद्धः तं परिहसन्, तं ब्राह्मणं परिहसन् स्वयमपि नदीजले अवतीर्य नदीजलं हस्तेन अंजलिना गृहीत्वा किमुच्यते तीरे ददाति, तीरे प्रक्षिपति जलम्, अंजलिना जलं गृहीत्वा तीरे प्रक्षिपति। बुद्धः एवं स्वयम् आचरति, तस्य जीवने अस्ति। अयं ब्राह्मणः विस्तति, अयि भो किं करोषि, एवं जलं तीरे एव प्रक्षिपसि, तत् किं प्रयोजनम् इति। स बुद्धः पृच्छति, तम् अंजलिना जलं कस्मैचिदपि ददाति, तत् किमर्थमिति। सूर्याय अर्घ्यं ददामि इति अयं ब्राह्मणः, वैदिकब्राह्मणो ब्रूते, अयं सूर्याय अर्घ्यं ददामि इति। ओ, सूर्यः तावान् दूरे तिष्ठति, सः कथं त्वया दत्तं जलं गृह्णाति? स बुद्धः वदति, किमर्थं तव जलम् एवं तीरे प्रक्षिपसि इत्युक्ते, मम क्षेत्रमस्ति दूरे, किञ्चित् दूरे, अविदूरे क्षेत्रमस्ति, अत एव तत् क्षेत्रार्थम् अत्र जलं ददामि इति वदति। वैदिकब्राह्मण वदति, क्षेत्रं तु बहु दूरे अस्ति, जलम् अत्र तीरे एव जलं ददासि, तटे एव, नद्याः तटे, तदिदं जलं तत्र क्षेत्रं कथं प्राप्नोति इति आक्षिप्ते सति बुद्धः तथैव आक्षेपं करोति। सुदूरे अस्ति सूर्योऽपि सुदूरे वर्तते, तव अंजलिना दत्तं जलं कथं सूर्यः गृह्णाति? कथं तुलनां करोति बुद्धः?
अत्र विवेको अस्ति किम्? लौकिके क्षेत्राय जलं तु लौकिकजलं अन्ते लौकिकं जलम्, अत्र तु सूर्याय दत्तं जलं तु भावनात्मकमिति। एतदपि निन्दां करोति, कर्माण्यपि निन्दति बुद्धः। एवं समयः अभूत्। सो कर्मणां निन्दा पशुहिंसायाः निरर्थकं तत्तु। एतत् विवेकं न कृत्वा ओ बुद्धः केवलं वैदिकधर्मविरोधी ओ ಈಕ್ವಾಲಿಟಿ एव उपदिशति, सर्वं होल् थिङ्ग् इस् विपरिवर्तितम् अल्लवे। दिस् विवेक, दट्स् वै ऐ टोल्ड वी अलोन् शुड डू बुद्धिजम्स विवेका, the examination of Buddhism, we alone should do it, and we have lost and we left it to foreigners. Foreigners are further distorting it and they are using Buddhism against Hinduism, that's all. Their goal is use Buddhism against Hinduism. Are they doing Viveka or using it against us? Okay, Om Shanti Shanti Shanti. Avashishtam Shvo Vakshami. एतत् सर्वं ह्यः एव वक्तव्यमासीत्, किन्तु समयाभावात् नोक्तः। अस्तु, ओम शान्तिः शान्तिः शान्तिः।